कदापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां बलयिता सतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। निःशेषच्युतेति पद्ये अवान्तरवाक्यार्थाः ये सन्ति तेषां सम्बन्धः स्नानेनापि वर्तते एवं च प्रतीयमानेन रमणरूपेण व्यङ्ग्येनापि अस्ति। पंडितराजेन अस्य पद्यस्य तथा व्याख्या कृता यथा व्यञ्जकानाम् अवान्तरवाक्यार्थानां साधारण्यं सिद्ध्यति। गतदिने विचारितं यत् स्तनतटे एव चन्दनच्यवनं स्नानेनापि भवति, यतो हि नायिका स्वभुजौ स्वस्तिकाकारेण कृतवती, भुजयोः अग्रभागौ स्कन्धयोः स्थापितवती। एवं करणेन तटभागे एव मुहुर्मुहुः भुजयोः स्पर्शात् तटे एव चन्दनच्युतिः जाता। भुजौ एवं कृत्वा वाप्यां स्नानस्य कारणं वर्तते त्रपा। त्रपायाः कारणानि सन्ति तत्र स्नान्तः युवानः। एवं अधरे एव रागः निर्मृष्टः न तु उत्तरोष्ठे। तस्य कारणं वर्तते यत् स्नानकाले गण्डूषजलस्य दन्तशोधनार्थं चाल्यमानस्य अंगुल्यादेश्च अधिक सम्मर्दः अधरोष्ठे एव जाता। एवं वाच्यदशायाम् एते अवान्तरवाक्यार्थाः स्नानेनापि साध्याः सन्ति। अतः एते वाक्यार्थाः स्नानं प्रति वाच्यं स्नानं प्रति अंगभूताः सन्ति। स्नान साधकत्वात् एवं यस्य प्रकरणस्य च ज्ञानेन पुनः व्यंजनया
उपभोग रूपः अर्थः बोध्यते। उपभोगेन तु तटादौ एव चन्दनादीनां च्यवनं संभवति इति पूर्वं प्रतिपादितं वर्तते। उपभोगेन कथं चन्दनच्यवनादीनां सिद्धि भवति। वाच्यदशायां नायके अधमत्वस्य कारणम् अस्ति परदुःखस्य अज्ञानम्। दुःखदातृत्वम् उपेक्षया दुःखदातृत्वम्। व्यंग्यदशायां नायके अधमत्वं यत् वर्तते तत्रापि दुःखदातृत्वम् एव कारणम्। किन्तु अत्र दुःखदातृत्वं नायके यद् वर्तते तत् सद्यः कृत दूती संभोगेन अस्ति। दूतीं संभुज्य नायकः नायिकां पीडितवान्, अतः स वर्तते अधमः। एवं व्यंजकानाम् अत्र साधारण्यं संभवति। यदि व्यंजकानाम् उपभोगेनैव सम्बन्धः स्यात् तदा मुख्यार्थवादः स्यात्। उपभोगः लक्षणा विद्या स्यात् इत्यादि पूर्वं प्रतिपादितम्। अद्य व्यंग्य पक्षे अवान्तर वाक्यार्थानां कथम योजनं भवति इति यत्र सूच्यते प्रतिपाद्यते। पंक्तिः अस्ति एवं साधारणेषु वाक्यार्थेषु अवान्तर वाक्यार्थाः यदा साधारणाः जाताः तदा वाक्यार्थेषु साधारणेषु सत्सु वाक्यार्थेषु हि स्नानजन्यत्वम् अपि वर्तते, उपभोगजन्यत्वम् अपि तत्र अस्ति। अतः ते साधारणाः वाक्यार्थाः सन्ति। तो एवं साधारणेषु वाक्यार्थेषु स्नान पक्षेपि वाक्यार्थानाम् अन्वयस्य संभवात् मुख्यार्थे बाधा भावात् मुख्यार्थस्य बाधा भावात् अतः नायिकायाः तात्पर्यार्थस्य झटिति अनाकलनात्। नायिकायाः तात्पर्यार्थः यः वर्तते नायककृतः दूती संभोगः, तस्य अर्थस्य झटिति अज्ञानात् कश्चिदपि दूती अपि झटिति नायिकायाः तात्पर्यार्थं न ज्ञातुं शक्नोति
यतो हि नायिकया ये तटादि घटिताः चंदनच्यवनादि रूपाः अवांतर वाक्यार्थाः उक्ताः ते स्नानतः अपि संभवन्ति। अतः तात्पर्यार्थस्य झटिति और अनाकलनात् द्युत्यापि अन्येनापि तत्र अनाकलनात् अज्ञानात् कुतोत्र लक्षणावकाशः कस्मात् कारणात् लक्षणायाः अवकाशः यत्र भविष्यति न भविष्यति। मुख्यार्थबाधो हि लक्षणायाः प्रथमं कारणम् कुतोत्र लक्षणावकाशः अनन्तरं च वाच्यार्थ प्रतिपत्तेः वाच्यार्थस्य ज्ञानात् अनन्तरं पश्चात् वक्तृबोधव्य नायकादीनां वैशिष्ट्यस्य प्रतीतो यदा चारित्रिक वैशिष्ट्यस्य प्रतीतिः भवति वाच्यार्थ बोधानन्तरं वापि स्नान रूप वाच्यार्थ बोधानन्तरं यदा वैशिष्ट्यं ज्ञायते केषां तो वक्तुः अत्र तो वक्त्री वर्तते नायिका अतः वक्त्र्याः नायिकायाः तो नायिकायाः वैशिष्ट्यं ज्ञायते कि नायिका नायकेन भूयो भूयो वंचिता उपेक्षिता। पुनश्च बोधव्या या वर्तते बोधव्या अस्ति यत्र दूती बोधयितुं योग्या बोद्धव्या बोधयितव्या इति शब्दस्य प्रयोगः उचितः किन्तु बोद्धव्य शब्दस्य एव प्रयोगः भवति न्यर्थः अत्र अंतर्भूतः अस्ति। तो बोधनीया या वर्तते दूती तस्याः अपि वैशिष्ट्यं यदा ज्ञायते सहृदयेन कह ज्ञास्यति तो सहृदयाः ज्ञास्यन्ति कि नायिका इदानीम् ईदृशी अस्ति नायकेन उपेक्षिता वर्तते नायकः भूयः भूयः अपराधं करोति इति सहृदयाः जानन्ति। एवं दूत्याः अपि वैशिष्ट्यं ज्ञायते कि एषा दूती सती नास्ति पतिव्रता नास्ति असती वर्तते। तो बोधव्या या वर्तते दूती एवं नायकः वर्तते यः अयमपि व्यभिचारी असत्पुरुषः इति यदा ज्ञायते आदि शब्देन प्रकरणं यदा ज्ञायते प्रसंगः अतः वाच्यार्थ प्रतीतेः अनन्तरं वक्तृबोधव्य नायकादीनां वैशिष्ट्यस्य प्रतीतौ सत्यां यदा प्रतीति भवति तदा किं भवति तदा अधमपदेन
स्वप्रवृत्ति प्रयोजकः दुःखदातृत्व धर्मः साधारणात्मा वाच्यार्थ दशायाम अपराधांतर निमित्तक दुःखदातृत्व रूपेण स्थितो व्यंजना व्यापारेण दूती संभोग निमित्तक दुःखदातृत्वाकारेण पर्यवस्यति इति आलंकारिक सिद्धांत निष्कर्षः अस्ति। कः अभिप्रायः? अधम पदस्य प्रवृत्ति निमित्तं वर्तते अधमत्वम्। अधमत्वं कस्मात् भवति? यः कश्चित् दुःखं ददाति दुःखदाता भवति सोऽधमः उच्यते। तो अधम पदस्य प्रवृत्ति निमित्तं यत् वर्तते अधमत्वं तस्य प्रयोजकः यः अस्ति दुःखदातृत्व रूपः धर्मः। अयं दुःखदातृत्व धर्मः साधारणात्मा अस्ति। साधारणः अस्ति आत्मा स्वरूपम यस्य। तो दुःखदातृत्व धर्मः नायके वाच्य दशायामपि वर्तते व्यंग्य दशायामपि वर्तते। किंच दुःखदातृत्व धर्मः साधारणः अस्ति। दुःखदातृत्वं हि अनेकैः कारणैः संभवति। तो दुःखदातृत्व धर्मः यः अस्ति स साधारणात्मा वर्तते, साधारण स्वरूपः अस्ति। यदि कस्मिंश्चित् पुरुषे अयम् अधमः इति शब्दः प्रयुज्यते तेन ज्ञायते यत् अत्र अधमत्वं कथं भवति। अवश्यम् एव अयम् अन्यं पीडयति, दुःखदाता अस्ति। तो दुःखदातृत्वं यत् वर्तते तदेव अधम पदस्य प्रवृत्ति निमित्तस्य अधमत्वस्य प्रयोजकं साधकं भवति। तो दुःखदातृत्वं साधारणः धर्मः। नाना कारणात् दुःखदातृत्वं कस्मिंश्चित् संभवति। किं किं कृत्वा अयं दुःखं ददाति। अतः दुःखदातृत्वस्य कारणानि बहूनि भवन्ति। अतः दुःखदातृत्व धर्मः साधारणः। तत्र वाच्यार्थ दशायां दुःखदातृत्वं यत् वर्तते नायके तस्य निमित्तं वर्तते अपराधान्तरम्, अन्यः अपराधः। प्रकृति दूती संभोगातिरिक्तः उपेक्षादि रूपः पदार्थः दुःखदातृत्वस्य निमित्तम् अस्ति। तो वाच्य दशायां नायके यत् दुःखदातृत्वं वर्तते तत् अपराधांतर निमित्तकम् अस्ति। त अपराधांतर निमित्तक दुःखदातृत्वेन तत्र स्थितः अस्ति दुःखदातृत्व धर्मः। तो वाच्यार्थ दशायां अपराधांतर निमित्तक दुःखदातृत्व रूपे
अन्यः अपराधः उपेक्षादिरूपः यः अपराधः तत् अपराधान्तरं तदेव निमित्तं यस्य तादृशं यत् दुःखदातृत्वं वर्तते तेन रूपेण स धर्मः स्थितः नायके वर्तते। वाच्यदशायां नायके विद्यमानस्य दुःखदातृत्वधर्मस्य कारणं वर्तते अन्यः अपराधः। अपराधे अन्यत्वम् अस्ति कस्मात् प्रकृत दूती संभोग भिन्नत्वात्। दूती संभोग प्रतियोगिक भेदाश्रयत्वं तत्र दुःखदातृत्वे अस्ति। किंतु यदा व्यंजना व्यापारः आगच्छति वाच्यार्थे निष्पन्ने सति तदा व्यंजना व्यापारेण सधर्मः दूती संभोग निमित्तक दुःख दातृत्वाकारेण पर्यवस्यति। दूती संभोगः एव वर्तते निमित्तं यस्य तद दूती संभोग निमित्तकं दुःखदातृत्वं तदाकारेण पर्यवस्यति इति आलंकारिक सिद्धान्तस्य निष्कर्षः अस्ति। नायके अधमत्वस्य निमित्तं यदस्ति दुःखदातृत्वं तस्य दुःखदातृत्वस्य वाच्यदशायां कारणं वर्तते नायककृतः दूती संभोग भिन्नः अन्यः अपराधः। व्यंग्यदशायां नायके यत् अधमत्वं वर्तते तस्य अधमत्वस्य कारणं दुःखदातृत्वम् एव अस्ति, किन्तु तत्र दुःखदातृत्वस्य कारणं वर्तते दूती संभोगः। एवं नायकः वाच्यदशायाम् उपेक्षादिना नायिकां पीडयति, अतः तत्र अधमत्वम् अस्ति। व्यंग्यदशायां तु अत्र नायकः दूती संभोगं विधाय नायिकां पीडितवान्, अतः दूती संभोग निमित्तकम् अत्र दुःखदातृत्वं वर्तते। इत्थं दुःखदातृत्व रूपस्य धर्मस्य साधारण्यम् अस्ति, किन्तु दुःखदातृत्वस्य वाच्यदशायां कारणं भिन्नं, व्यंग्यदशायां कारणं भिन्नम्। एवं सर्वत्र व्यंजकानां साधारण्यम् एव इति ज्ञातव्यम्। आलंकारिकाणाम् एष एव सिद्धान्तः। अप्पय दीक्षितेन तु व्यंजकानाम् अवसाधारण्यम् उक्तम्, तन्न समीचीनम्।
पुनः पंडितराजः चित्रमीमांसायाम् अपैदीक्षितेन अत्र यद अभिहितं तदपि उद्धृत्य वदति यत् व्यञ्जकानाम् असाधारण्यस्य प्रतिपादनाय इदमपि यदुक्तम् अपैदीक्षितेन तदपि निरस्तं भवति। व्यञ्जकानां साधारण्यस्य सर्वालंकारिक स्वीकृतत्वात्। अग्रे अस्ति एतेन अनेन व्यञ्जकानां साधारण्यस्य प्रतिपादनेन निशेषच्युत इति पद्ये अवान्तरवाक्यार्थाः ये संभोगस्य व्यञ्जकाः सन्ति तेषां मत्कृतया एतादृशा व्याख्यया साधारण्यं प्रतिपादितम्। अतः एतेन साधारण्येन अपैदीक्षितस्य निरस्तं तदपि निरस्तं यदुक्तं तन्निरस्तं। तो किम उक्तम् अपैदीक्षितेन कि अधमत्वम् अपकृष्टत्वम्। अधमत्वं किं वर्तते तो अपकृष्टत्वम्। अपकृष्टः यः पुरुषः वर्तते स एव अधमः उच्यते। तो अधमत्वम् अपकृष्टत्वम् अस्ति नायके। इत्थं कस्मिंश्चिदपि नायके अधमत्वस्य कारणं जातिः स्यात् अथवा कर्म भवेत्। तो अधमत्वम् अपकृष्टत्वम् उच्यते तच्च अधमत्वं जात्या कर्मणा वा संभवति। कश्चित् पुरुषः यदि जात्या अपकृष्टः अतः तत्रापि अपकृष्टत्वम् अधमत्वम्। एवं च कर्मणा भवति। यदि जात्या अपकृष्टः नास्ति महाकुलीनः वर्तते किंतु यदि कर्म तथा करोति दुराचरणं करोति तो दुराचार रूप कर्मणा तत्र अपकृष्टत्वम् आयाति। निःशेषेति पद्ये वर्ण्यमानः यः वर्तते नायकः तस्मिन् जात्या यः वर्तते अपकर्षः। जात्या यत् अधमत्वम् अस्ति तत् अधमत्वं जाति प्रयोज्यम् अधमत्वम् उत्तम नायिका प्रकाशयितुं न शक्नोति। यतो हि एषा नायिका उत्तमा वर्तते तं नायकं पूर्वं स्वीकृतवती। इदानीं स नायकः इमां त्यक्तवान् इति तु अन्यत् वर्तते। किंतु जाति प्रयोज्यम अपकर्षम उत्तम नायिका न वदति। तदेव उच्यते तत्र अधमत्वे अपकृष्टत्वे जात्यापकर्षम नोत्तम नायिका नायकस्य वदति। उत्तमा या नायिका भवति सा
स्वीकृतस्य स्वयं स्वीकृतस्य नायकस्य अपकर्षं न वदति, न दूती समक्षेपि सखी समक्षेपि न वदति उत्तम नायिका तम यत मदीयः नायकः जन्मना अपकृष्टः वर्तते। तर्हि अधमत्वम् अत्र कर्मणा एव वर्तते। नायकस्य तादृशं दुष्कर्म भवेत् येन दुष्कर्मणा नायिका नायकम् अधमं वक्ति कि तस्य अधमस्य अन्तिकं त्वं न गता इति। तत्र कर्माणि अपि द्विधा भवितुम् अर्हन्ति। कानिचित् कर्माणि प्राचीनानि भवेयुः। प्राचीनानि नाम दूती संप्रेषणात् पूर्वं नायकेन यानि दुष्कर्माणि कृतानि तानि प्राचीनानि कारणानि सन्ति, कर्माणि सन्ति। अतः दूती संप्रेषणात् यानि पूर्वं दुष्कर्माणि सन्ति तद्वशादपि नायके अधमत्वं संभवति। पुनश्च सम्प्रति दूती प्रेषणादनन्तरं दूती तत्र गतवती, नायकेन दूती संभुक्ता। अतः दूती संभोग रूपः यः इदानीन्तनः वर्तते पदार्थः कारणम् अधमत्वस्य। तो इत्थम् अधमत्वं यत् वर्तते, दुःखदातृत्वं यत् वर्तते नायके, तस्य निमित्तं प्राचीन कर्मापि भवितुम् अर्हति। इदानीन्तन दूती संभोग रूपम् अपि कर्म संभवति। अत्र नायिका दूतीं प्रति स्वनायकम् अधमं यद् वदति तत्र अधमत्वस्य कारणम् इदानीन्तनम् एव दूती संभोगः वर्तते। यतोहि दूती संभोगात् प्राक्तनानि यानि दुष्कर्माणि सन्ति तानि तु नायिकया सोढानि क्षान्तानि। नायिका प्राचीन दुष्कर्मणां कृते नायकाय क्षमां प्रदत्तवती दत्तवती। अतएव तु दूतीं प्रेषितवती नायकम् अनुकूलयितुम्। अतः अत्र अधमत्वस्य कारणं दूती कर्म एव वर्तते। अत्र उच्यते तत्र जात्यापकर्षं नोत्तम नायिका नायकस्य भक्ति नापि स्वापराध पर्यवसायी दूती संभोगादि हीन कर्माति रिक्तेन कर्मणा।
स्वकीयः यः अपराधः वर्तते नायकस्य यः वर्तते अपराधः तत्पर्यवसायी यत् वर्तते दूती संभोगादि। तो दूती संभोगादिना हीनम रहितम यत् वर्तते प्राचीनम कर्म। अतः हाँ एवं अत्र अस्ति स्वापराध पर्यवसायी दूती संभोगादि रूपम यत् वर्तते हीनम कर्म नीचम कर्म नीच अधम कर्म वर्तते। तस्मात् कर्मणः अतिरिक्तेन कर्मणा अत्र नायकगतम अधमत्वम नायिका न वदति। उत्तम नायिका नायकस्य स्वापराध पर्यवसायी दूती संभोगादि रूपम यत् हीनम कर्म वर्तते तदतिरिक्तेन तद्भिन्नेन कर्मणा अत्र अपकर्षम नायके अधमत्वम न वदति। दूती संभोगादि रूपम यत् हीनम कर्म वर्तते तत् अधमत्वे पर्यवस्यति। अतः स्वपदेन अत्र अधमत्वम अपि ग्राह्यम। अधमत्वे पर्यवस्यति अथवा स्वशब्देन नायकः ग्राह्यः। स्वकीयः यः वर्तते स्वः वर्तते नायकस्य यः अपराधः तत्पर्यवसायी दूती संभोगादि रूपम यत् हीनम कर्म वर्तते तर्हि तदतिरिक्तेन कर्मणा यत्र नायके अपकर्षम उत्तम नायिका न वदति। तादृशं च कर्म दूती संप्रेषणात् प्राचीनम सोढ़म एव। दूती संप्रेषणात् प्राचीनम प्राक्तनम यत् वर्तते दूती संभोगादिहीन कर्मातिरिक्तम कर्म तत्तु सोढ़म एव इति न उद्घाटनार्हम्। अतः प्राचीन कर्मजन्यम दुःखदातृत्वम तत्प्रयोज्यम अधमत्वम च अत्र नायिकया उद्घाटनस्य प्रकाशनस्य अर्हं नास्ति योग्यं नास्ति। अत्र नायिका व्यंग्य पक्षे दूती संभोग निमित्तक दुःखदातृत्वेन नायकस्य अधमत्वं वक्ति। अतः न उद्घाटनार्हम् इति इतर व्यावृत्या एवं अत्र अधमत्वं यत् वर्तते तेन जातिजन्याधमत्वस्य जाति प्रयोज्याधमत्वस्य प्राचीन कर्म प्रयोज्याधमत्वस्य च व्यावृत्ति भवति। नायके यत् अधमत्वं वर्तते तत् दूती संभोग प्रयोज्यम् एव अस्ति न तु प्राचीन दुष्कर्मजन्यम।
अधमत्वम् अत्र विवक्षितम् अस्ति। अतः इतर व्यावृत्त्या इतरस्य अधमत्वस्य प्राचीन कर्मजन्य दुःखदातृत्व प्रयुज्यस्य अथवा जाति प्रयुज्या धमत्वस्य व्यावृत्तिः भवति, निषेधः भवति। अतः संभोग रूपम एव पर्यवस्यति। अतः संभोग रूपम एव अत्र यत् कर्म वर्तते तदेव कर्म नायके अधमत्वस्य प्रयोजकम् अस्ति। दूती संभोग रूपेण कर्मणा नायिका नायकम् अधमम वक्ति। तो पंडित राजा कथयति एतेन अर्थात मद व्याख्यान रीत्या व्यंजकानां साधारण्यस्य प्रतिपादनेन अपैदीक्षितेन अधमत्वम् अपकृष्टत्वम् इति आरभ्य संभोग रूपमेव पर्यवस्यति इति यदुक्तं तदपि निरस्तं, तदपि खंडितं भवति। विदग्धा उत्तम नायिका च जा वर्तते तत्सा सखी समक्षम तदुपभोग रूपस्य स्वनायकापराधस्य स्फुटं प्रकाशनं न संभवति। या विदग्धा चतुरा च नायिका भवति सा सखी समक्षम, सख्यः अपि तत्र सन्ति, दूती तु अस्त्येव नायिकायाः अन्याः सख्यः अपि तत्र सन्ति। अतः सखीनां समक्षम एव नायिका दूतीम् एवं वदति। तर्हि तदुपभोग रूपः यः वर्तते स्वनायकस्य अपराधः। तदिति शब्देन दूत्याः ग्रहणम्। तो दूत्याः उपभोग रूपः यः वर्तते स्वनायकस्य अपराधः, तम अपराधं विदग्धा उत्तम नायिका सखीनां समक्षं प्रकाशयितुं नार्हति। तथा प्रकाशनम् अतितमाम् अनुचितं भवति। अतः वाच्य दशायाम् एवं वक्तव्यम् यत् प्राचीनानि एव जानि कर्माणि सन्ति तानि यद्यपि दूती संप्रेषणेन नायिकया सोढानि क्षान्तानि, किन्तु तादृशानि कर्माणि दुष्कर्माणि नायकस्यासन् यानि नायिकायाः कृते असह्यानि जातानि। कि अयं कीदृशः भ्रष्टः वर्तते यत् पुनः पुनः तादृशमेव दुष्कर्म करोति। तो पूर्वकृतानाम् एव दुष्कर्मणां सोढानामपि दुष्कर्मणाम् असह्यतया प्राचीन कर्म प्रयोज्यम एव दुःखदातृत्वं नायके मत्वा ऐसा नायिका नायकम् अधमं कथयति। तब प्राचीन दुष्कर्म प्रयोज्यम एव अधमत्वम्
अधम पदेन वाच्य दशायां प्रतिपादयितुम इष्टम वर्तते। तो उपेक्षाकृता नायकेन उपेक्षा अस्ति, पुनः पुनश्च स नायकः अन्याभिः सहापि नाना दुष्कर्माणि विधाय नायकं नायिकां पीडयति। अतः प्राचीनापराधान् एव स्मृत्वा तेषाम् अपराधानाम् असह्यतया तदपराध प्रयोज्यम् अपि यदुमत्मं नायके वाच्यदशायां संभवति। इत्थम वाच्यदशायां प्राचीन दुष्कर्म प्रयोज्यम् अधमत्वं ग्राह्य, व्यंग्यदशायां तु दूती संभोग प्रयोज्यम् अधमत्वं ग्राह्यम्। वाच्यदशायां नायके अधमत्वं पूर्व दुष्कर्मभिः सिद्धम् अस्ति इति वक्तुम् इच्छति। व्यंग्यदशायां तु दूती संभोगः एव अधमत्वस्य प्रयोजकं कारणम् अस्ति। तदेव उच्यते विदग्धोत्तम नायिकायाः विदग्धा चासौ उत्तमा जा नायिका वर्तते तस्याः सखी समक्षं सखीनां समक्षं तदुपभोग रूपस्य तस्याः दूत्याः उपभोगः वर्तते रूपं स्वरूपं यस्य तस्य स्वनायकापराधस्य स्वशब्देन नायिका यत्र ग्राह्या कि स्ववक्त्री या नायिका वर्तते तस्या यः नायकः तस्य अपराधस्य स्फुटं स्पष्टतया प्रकाशयितुम् अतितमाम् अनौचित्येन नायिका दूती संभोग रूपम अपराधम प्रकाशयितुं तु इच्छति, किंतु स्फुटं प्रकाशयितुं न इच्छति, व्यंजनया प्रकाशयितुम् इच्छति। तो स्पष्टतया प्रतिपादनम् अत्र न विवक्षितम्, अतएव स्फुटं दत्तम्। तस्फुटं प्रकाशयितुम् अतितमाम् अनौचित्येन प्राचीनानामेव पुरातनानामेव प्राक्तनानामेव सोढानामपि क्षान्तानामपि अपराधानाम् असह्यतया असह्यत्वेन दूतिं प्रति प्रतिपिपादयिषितत्वात् कि दूतिं प्रति वाच्यदशायां प्राचीनाः एव नायकापराधाः प्रतिपादयितुम् इष्टाः सन्ति, स्फुटतया प्रतिपादयितुम् इष्टाः सन्ति। और अस्फुटतया अर्थात गूढ़तया व्यंजनावृत्त्या संभोग कृतम् एव अधमत्वं प्रतिपादयितुम् अभिष्टम् अस्ति इति दिक्। एषा दिक् दर्शिता भवति। संक्षेपे न उक्तम् इति पंडितराजः कथयति। अत्र किमपि अन्यदपि वक्तव्यं वर्तते, किन्तु विस्तार भयात् एवं च प्रसंगान्तरं भवेत्, एतदर्थं विरम्यते। इत्थम् अप्पय दीक्षितेन व्यञ्जकानाम् अत्र निशेषेति पद्ये यत् असाधारण्यम् उक्तम् तन्न समीचीनं, साधारण्यम् एव वक्तव्यम्
वाच्यदशायां नायके अधमत्वस्य कारणं प्राचीनाः एव अपराधाः कारणानि सन्ति। व्यङ्ग्यदशायां तु अधमत्वस्य कारणं द्युतिसंभोगः अस्ति। इत्थम् उत्तमोत्तम काव्यस्य प्रकरणं यत्र गंगाधरे वर्तते तत्पूर्णताम् इति। अत्र किं किं विचारितम् तर्हि समासे न वक्तुं शक्यते। यत्र शब्दः अपि गुणीभूतः भवति तदर्थः व्यञ्जकः वाच्यः अपि गुणीभूतः भवति। तो गुणीभावितौ शब्दार्थौ यत्र चमत्कारिणं प्रधानम् अर्थं व्यञ्जनया बोधयतः तत्काव्यम् उत्तमोत्तमम् अस्ति। इदमेव काव्यं ध्वनिः उच्यते। अस्योदाहरणं शयितासविधेऽप्यनीश्वराय अस्ति। अत्र गुणीभाविताभ्यां शब्दार्थाभ्यां नायिकायां नायक विषया रतिः व्यज्यते। रतिरूपः एव व्यङ्ग्यार्थः यत्र प्रधानम् अस्ति। यद्यपि यदा अयं शयितः स्यात् तदा अस्य मुखं चुम्बेयम् इति नायिका गता चुम्बनेच्छापि व्यज्यते, किन्तु सा चुम्बनेच्छा विशेष रूपा इच्छा विशेषः अस्ति। और मनोरथ पदम तत्र प्रयुक्तम वर्तते। तो मनोरथ पदेन मनोरथत्वेन याकारेण सर्वाः इच्छाः तत्र वाच्याः जाता। अतः मनोरथत्वेन रूपेण सामान्याकारेण चुम्बनेच्छा विशेषः अपि अभिधया स्पृष्टः। अतः स चमत्कारी नास्ति। केनापि प्रकारेण अभिधया अस्पृष्टः अभिधायाः अविषयीभूतः यः अर्थः व्यङ्ग्यः स एव चमत्कारी इति आलंकारिकानां सिद्धान्तः वर्तते। पुनः विचारितम् अत्र त्रपायपि व्यज्यते मीलन्नयना इति कथनेन। तर्हि उक्तं त्रपायाः अपि अत्र व्यङ्ग्यत्वं तु अस्ति, किन्तु तस्याः प्राधान्यं नास्ति। पुनश्च गुरुजनमध्यगता इति द्वितीयम् उदाहरणं दत्तम्। यत्र गुणीभाविताभ्यां शब्दार्थाभ्याम् अमर्षरूपः भावः प्राधान्येन व्यज्यते। अमर्षरूपः भावः ध्वनिः तत्र अस्ति। तत्रापि उत्तमोत्तमत्वम् अस्ति। एवमेव तल्पगतापि च सुतनुः इति तृतीयम् उदाहरणं वर्तते। अस्मिन् उदाहरणे प्रकरणं स्फुटं नास्ति। अतः प्रकरणादि ज्ञान विलम्बेन विभावादि ज्ञान विलम्बः भवति। अतः रसप्रतीतो विलम्बः मान्थर्यं भवति। अतः अत्रापि रसः प्रतीयते, किन्तु स संलक्ष्यक्रमः अस्ति। मम्मटादिभिः
रसः अलक्ष्यक्रम एव उक्तः, किन्तु पंडितराजः रसम् असंलक्ष्यक्रममपि स्वीकरोति। एतत् अस्य आननस्य अन्ते विस्तरेण प्रतिपादितम् अस्ति। एवं उत्तमोत्तम काव्यं यद् वर्तते तदेव ध्वनि काव्यम् अस्ति। त्रीणि उदाहरणानि यस्य दत्त्वा पंडितराजः निशेषच्युतचन्दनम् इति पद्यस्य चित्रमीमांसायां यद् व्याख्यानं वर्तते तस्य समालोचनं कृतम्। चित्रमीमांसायां सर्वत्र एव शब्दः प्रयुक्तः। स्तनयोः तट एव, दूर प्रान्तभागे एव, एवं एव इति पदप्रयोगः अस्ति। तो एवकारेण तत्र व्यञ्जकानाम् असाधारण्यं प्रतिपादितम्। एते व्यञ्जकाः संभोगमात्रेण जन्याः सन्ति, यथा धूमः वह्निमात्रेण जन्यः तथा। तर्हि पंडितराजेन मम्मटादीनां मतविरोधः दर्शितः। ते अत्र चन्दनच्यवनादीनां व्यञ्जकानां साधारण्यम् एव उक्तवन्तः। स्नानेनापि एतानि व्यञ्जकानि सम्भवन्ति। तो व्यञ्जकानां साधारण्यं भवति और भवता तु असाधारण्यम् अत्र प्रतिपाद्यते। मम्मटादिभिः साधारण्यं प्रतिपादितम्। अतः तव व्याख्यानस्य पूर्वग्रन्थैः सह विरोधः अस्ति। किंच उपपत्ति विरोधः अपि वर्तते, युक्ति विरोधः, सिद्धि विरोधः। अत्र ध्वनित्वं स्वीक्रियते, अत्र व्यङ्ग्यार्थस्य प्राधान्यं स्वीक्रियते। मम्मटादिभिः सर्वैः व्यङ्ग्यार्थः वर्तते तदन्तिकमेव रन्तुं गतासि। तदन्तिक गमन प्रयोज्यं रमणम्, अर्थात् तदन्तिक गमन प्रयोज्यः दूती संभोगः व्यङ्ग्यार्थः अस्ति। अस्य अर्थस्य व्यङ्ग्यत्वं न संभवति। यदि व्यञ्जकाः असाधारणा भवन्ति तदा अस्य अर्थस्य अनुमेयता स्यात्। व्यञ्जकानां साधारण्यं व्यञ्जनायाः अनुकूलं भवति, असाधारण्यं तु अनुमानस्य अनुकूलं भवति। तर्हि तदन्तिकगमनस्य तत्प्रयोज्य रमणस्य च अनुमेयत्वं स्यात्। किंच कथंचित् यदि स्वीक्रियते शब्दप्रमाणस्य गतिः, तर्हि अवान्तरवाक्यार्थानां स्नानेन भवदुक्तरीत्या बाधितत्वात् दूती संभोगस्य लक्षणा वेद्यता स्यात् अथवा अर्थापत्ति प्रमाण वेद्यता स्यात्। तो तदन्तिक गमन रूपः अर्थः विपरीत लक्षणया लक्ष्य स्यात्। एवं तदन्तिक रमण रूपः अपि यः अर्थः वर्तते सोऽपि तत्र रमण रूपः अर्थः अपि भवदुक्तरीत्या अधम पदार्थ पर्यालोचन रीत्या तत्र अर्थापत्ति वेद्यता संभवति। कथंचित् शब्द प्रमाणस्य प्रवृत्तौ व्यंजना वेद्यता यदि स्वीक्रियते तर्हि संभोग रूपः अर्थः यः वर्तते स तु वाच्यानाम् अवान्तर वाक्यार्थानां
साधकः अस्ति यतः वाच्यार्थ साधकत्वात् वाच्य सिद्ध्यंग व्यंग्य नामकं गुणीभूत व्यंग्यम इदं काव्यं स्यात् न तु ध्वनित्वं स्यात्। अतः व्यंजकानां साधारण्यम् एव स्वीकरणीयम्। मुख्यार्थ लक्षणया अनुमानेन अर्थापत्या च एतादृशस्य अर्थस्य बोधनं स्फुटतया भवति। उत्तमनायिका स्वविवक्षितं तात्पर्यार्थं सखी समक्षम् अत्र स्फुटं वक्तुं न अर्हति। इत्थम् अप्पय दीक्षित व्याख्यानम् अस्मिन् प्रकरणे समालोचितम्। व्यक्ति अप्पय दीक्षितेन एव शब्दः यः प्रयुक्तः तेन व्यञ्जकानाम् असाधारण्यम् एव सिद्ध्यति इति पंडितराजः वदति। किन्तु चित्रमीमांसायाः एका धराटीका वर्तते, तस्याम् उक्तं वर्तते यत् पंडितराजेन एवं न वक्तव्यम्, एव शब्दः तत्र संभावनां द्योतयति न तु असाधारण्यं प्रतिपादयति। एवेचा नियोगे इत्यत्र एव शब्दस्य अर्थः नियोगः अपि भवति, अवधारणम् अपि भवति, अनवक्लृप्तिः अपि भवति। अतः एव शब्दं प्रयुज्य संभोगस्य संभाव्यमानता प्रतिपाद्यते अप्पय दीक्षितेन कि स्नानापेक्षया स्नानेपि एतानि विशेषणानि एते अवान्तरवाक्यार्थाः स्नानेनापि सम्बद्धाः सन्ति, किन्तु अधिकम् उपभोगेन व्यङ्ग्येन सम्बद्धाः सन्ति इति कथनस्य तात्पर्यं वर्तते इति तत्र प्रतिपादितम्। अस्तु, अद्य एतावदेव। पुनः सोमवासरे द्वितीयं यत् काव्यं वर्तते तद्विषये विचारयिष्यते।